श्री गणेशाय नमः। श्री कनकधारा स्तोत्रम्। अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमितनङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः। गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे। सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथ गृहिणीं मृताब्धिपुत्रीं
कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मिभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि वदभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदर्ति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिवेशमित्नङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भावेन मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल
माङ्कुशगन्धमाल्य शोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम् दिग्हस्तिभि कनक कुंभ मुखावसृष्ट स्वर्वाहिनी विमल चारु जलप्तुलांतांगीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथ गृहिणीं मृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि उद्भाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदर्ति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भावेन मम भुजङ्गसयाङ्गनायाः बावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि
मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः। त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथ गृहिणीमृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां। प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं। त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि उद्भाविताशया। अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमितनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः। गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति। षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै
नमोस्तु दुग्धोदधिजन्मभूत्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यतानि विभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि वदभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदर्ति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्तिभि कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मिभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि वधभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भावेन मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनिमन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयाद्रा
दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि वधभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमिनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन् मम भुजङ्गशयाङ्गनायाः बावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः
दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गसिसौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि वधभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदर्ति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेवा
मातुः समस्त जगतां महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यतानि विभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि वदभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः
बाह्वन्तरे मधुजिता श्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि उद्भाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धं
इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिवेशमित्नङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भावेन मम भुजङ्गसयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि वधभाविताशया अंगं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः
प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमिनङ्गतन्त्रम् आके करस्थितकनीनकपक्ष्मिनेत्रं भूत्यै भवेन् मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्ते कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमैत्रभुवनमातरं रमां गुणादिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि उद्भाविताशया
अंगम हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमकृपा प्रणिहितानि गतागतानि मालाद्रसो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमिनिमेषमित्नङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मिनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमता खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पते तदेह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गिर्देवतेति गरुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रम्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभुवानि सरोरुहाक्षि त्वद्वन्वदानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरी भजे सरसजनले सरोजहस्ते धौतल माङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्ताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्वतरङ्गितैर्पाङ्गै
अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ते स्तुतिभिर्मीभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणादिकां गुरुत्तरभाग्यभागिनो भवन्ति ते भुवि उद्भाविताशया